ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतैयच्च भव्यम् उतामृतत्वस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामतो शासनानशने अभि तस्माद्भिराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्मयद्मस्य रद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधकृताः देवा यज्ञं तन्वाणाः अबध्नन् पुरुषं पशुं तैयज्ञं परीषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदार्ज्यं पशुगुस्तागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः वृषः सामानि जिज्ञिरे चन्दाहुं च यज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एके चोभयादतः गावो ह यज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं ह्यददुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपाधा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य यद्वैस्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रातु तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्नु यदास्ते धाता पुरस्ताद्यमुदा जहरां चक्रप्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्भ्यः सम्भूतपृथिव्यैरसाच्च विश्वकर्मणः संवर्तताधि तस्य त्वष्ठा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा अचन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम् ॐ तच्चैयोरावृणीमहे गातुयज्ञाय गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्तिः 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 ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं पदं
विश्वतः परमान्यत्यं विश्वन्नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यच्च किञ्चिज्जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशगुं हृदयं चाप्यधोमुखम् अधो निष्ट्यावितस्त्यान्तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महतु सन्ततगुं शिलाविस्तुलं वत्याकोशसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रविभवन्तिष्ठन्नाहारमजरकरिः सोऽघ्रभुग्विभजन्तिष्ठन्नाहारमजरः तिर्यगोर्ध्वमदस्यायैरस्मयस्तस्य सन्ततां सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अनीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्ताद्विद्युल्लेखवभास्वरां नीवारशोकवत्तन्वी पीताबा आस्वत्यनुपमाम् तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्दः सोऽक्षरः परमस्वराट् ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् ॐ शान्तिः ॐ विष्णोर्नुकं वीर्याणि प्रवोचय्य पार्थिवानि विममे रजागुंसि यो अस्कभायदुत्तरगुं सदस्तं विचक्रमाणस्त्रेधोरुगायो विष्णोरराटमसि विष्णो पृष्ठमसि विष्णो स्नप्ते एस्तो विष्णोस्यूरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वां तदस्य प्रियमभिपादो अस्यां नरो यत्र देवयवो मदन्ति उरुक्रमस्य सहि बन्धुरित्तां विष्णोः पदमे परमे मध्व उत्सहां प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषुस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वां परो मात्रया तनुवावृधानां न ते महित्वमन्वस्नुवन्ति उभेते विद्मरजसे पृथिव्या विष्णो देवत्वं परमस्य विश्वे विचक्रमे पृथिवीमेषयेतां क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासो अस्य कीरयो जनासः ऊरुक्षितिगुं सुजनिमा चकारां तिर्देव पृथिवीमेषयेतां विचक्रमे चतर्षसं महित्वा प्रविष्णुरस्तु तव सस्तवीयान् त्वेषु गह्यस्य स्थविरस्य नाम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेदानि ददे पदं समूढमस्य पागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदा आभ्यः ततो धर्माणि धारयन्नो विष्णो कर्माणि पश्यत यतो व्रतानि पस्पसे यन्द्रस्य युज्यः सखा तद्विष्णो परमं पदगुं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततं तद्विप्रासो विपन्यवो जागृवांसः समिन्धते विष्णोर्यत्परमं पदं पर्याप्त्या अनन्तरायाय सर्वस्तोमोतिरात्र
सर्वोत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति। ॐ शान्तिः शान्तिः शान्तिः। ॐ सहस्रशीर्षां ॐ हिरण्यवर्णां हरिणीं ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणहम् अस्य पूर्वां रथमध्याम् अस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वावृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमान् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्निर्नुद मे गृहातु गन्धद्वारान् दुरादर्शान् नित्यपुष्टाङ्करीषिणीम् ईश्वरीगुं सर्वभूतानां तामियोपह्वये श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रेयस्यतां यजः कर्दमेन प्रजा भूता मयि सम्भव कर्दमां श्रियं वाचय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवसमे गृहे निच देवीं मातरं श्रियं वाचय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यक्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषाणहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयातु श्रीर्वच्चस्वमायुष्यमारोग्यमाविधात् पवमानं महीयते धान्यं धनं पशुं भवपुत्रलाभं शतसंवत्सरं दीर्घमायुः ॐ शान्तिः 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 ॐ भूमिर्भूम्नाद्यौर्वरिणान्तरिक्षं महित्वा उपस्थेते देव्यदितेऽग्निमन्नाधमन्नाध्यायाधधे आयङ्गौ पुष्णिरक्रममीदसनन्मातरं पुनः पितरं च प्रयन्तुवः त्रिगुंसद्धाम विराजति वात्पतङ्गायसि श्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना व्यक्यन्महिषस्सुवः यत्त्वा आक्रुद्धः परोपमन्युना यदवत्यां सुकल्पमग्ने तत्तव पुनस्तोद्धीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुतद्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेधिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी ब्रह्मवचसः पितृनागश्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूवरी सदने सत्यायने सीधा समुद्रवती सावित्री हनो देवी मह्यङ्गी महीधरणी महोव्यदिष्टा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषिणी इन्द्रपत्नी व्यापिनी सुरसरिदिह वायुमती जलशयनी श्रियन्दा राजा सत्यन्दो परिमेदिनीं स्वोपरि धत्तं परिघायां
विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम् ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयातु शृण्वन्ति श्रोणाममृतस्य गोपां पुण्यामस्या उपशृणोमि वाचं महीं देवीं विष्णुपत्नीमजूर्यां प्रतीचीमेनागुं हविषा यजामः त्रेधा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तच्छ्रोणैति श्रवयिच्यमानां पुण्यग्श्लोकै यजमानाय कृण्वति ॐ शान्तिः शान्तिः शान्तिः। ॐ नीलां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः गृणाहीं कृतवती सवितराधिपत्यै पयस्वतीरन्तिराशानो अस्तु ध्रुवादिशां विष्णुपत्यघोरास्येषानासहसो यामनोतां ध्रुवादिशां विष्णुपत्न्यघोरास्येषानासहसो यामनोतां बृहस्पतिर्मातरिस्वोत वायुः सन्दुवानावाता अविनो गृणन्तु विष्टम्बो दिवो दरुणपृथिव्या अस्येस्याना जगतो विष्णुपत्नी ॐ महादेव्यै च विद्महे श्रीभूशक्त्यै च धीमहि तन्नो नीला प्रचोदयातु ॐ शान्तिः शान्तिः शान्तिः। ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः परुषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मा स्वस्तिभिरति दुर्गाणि विश्वां पोश्च पृथिवी बहुला नवुर्वी भवातोकायतनयाय जय्योः विश्वानिनो दुर्गः जातवेदस्सिन्धुन्ननावा दुरितातिपरिशीम् अग्ने अत्रिवन्मनसा गृणाणोऽस्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं भुवेम परमाः सदस्तातु स नः परुषदति दुर्गाणि विश्वाक्षामद्देवो अतिद्रुतात्यग्निः प्रत्नोषिकमेढ्यो अध्वरेषु सनाच्च होता नव्यश्च सस्यं स्वाञ्च आग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व गोविरजुष्टमयुजो निषक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवीन् लोकैहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयातु ॐ शान्तिः शान्तिः शान्तिः।